वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं इतः पूर्वं सत्रत्रयं प्रायः पाठत्रयं वर्णपरिचयार्थं गतम् इतोपि आवश्यकमस्ति। वर्णानाम् उच्चारणस्थानानि कति सन्ति इति एकः विषयः आलोचितः। तत्तत् स्थाने वर्णोच्चारणात् पूर्वं मुखविवरस्य का स्थितिः भवति। जिह्वायाः तत्तद् अंशस्य मुखस्थेन अंशेन कीदृशः सम्बन्धः भवति तत्स्थितिविषये आलोचना कृता। एवञ्च प्रत्येकं स्थानेभ्यः यथा कण्ठः इति स्थानं तर्हि ततः कति वर्णाः सम्भवन्ति इति आलोचना अस्माभिः कृता। एवञ्च तेषां वर्गीकरणम् उच्चारितानां वर्णानां स्वराः वर्गीयव्यञ्जनानि ततः परम् अन्तस्थाः ततः परम् ऊष्माणः इति रूपेण विभाजनम् अपि अस्माभिः कृतम्। एवञ्च स्वरेषु अपि अ, अनुनासिकः कः भवति अननुनासिकः कः भवति इति आलोचना कृता। तथैव एकस्य स्वरस्य उदात्तः अनुदात्तः स्वरितः यः भेदः भवति सोऽपि अस्माभिः आलोचितः। ह्यस्तनपाठे अस्माभिः स्वरितः यः भवति तस्य पूर्वार्धभागः उदात्तः उत्तरार्धभागः अनुदात्तः इति एतावत्पर्यन्तम् आलोचना कृता। ततः परं अ, स्वरितात् परं यदि स्वरितः स्यात् अथवा उदात्तः स्यात् अव्यवहित परं तर्हि स्वरितस्य यः उत्तरार्धभागः अनुदात्तः भवति तस्य उच्चारणम् अनुदात्तमेव भवति। परन्तु स्वरितात् परं यदि अनुदात्तः आयाति तर्हि अनुदात्तस्य उच्चारणम् उदात्ततरं भवति इति अस्माभिः ह्यस्तनपाठे अन्ते उक्तम्। तद्विषये कः विस्तरः इति किञ्चित् आलोचनीयमस्ति। तदर्थं किञ्चित् विषयः अग्रे नीयते। तदर्थम् उदाहरणानि कानिचन आवश्यकानि। तत्र इदमपि उक्तं तदानीं यत् स्वरितात् परं यदि अ, अनुदात्तः प्रचयः वा भवति तर्हि अनुदात्तभागस्य उदात्ततरम् उच्चारणं भवति। प्रचयः वा कः भवति इत्यपि आलोचनीयमस्ति। तर्हि प्रचयः कः एवञ्च उदात्ततरम् उच्चारणम् अनुदात्ततरम् उच्चारणं किम् इति आलोचनीयमस्ति। तत्र उदाहरणं सम्मुखे आवश्यकं। तदर्थं वयम् अस्माकं फलकं पश्यामः। अत्र किम् उदाहरणं ऋग्वेदस्य अयम् आद्यः मन्त्रः अग्निमीळे पुरोहितम् इति तस्य अयम् अंशः वर्तते। अग्निमीळे इत्यत्र अ, यदि इदं किञ्चित् बृहदाकारकं कुर्मः तर्हि अत्र अ इति वर्णः वर्तते। तस्य अधः रेखा वर्तते। अयम् अनुदात्तः अकारः ग न इ। अत्र अ ग न इ इति अस्ति। ततः परं म इ
ळ ए इति एवं क्रमेण वर्णाः सन्ति इति अस्माभिः बोद्धुं शक्यते, न क्लेशः। वयम् इदं पठितवन्तः यत् व्यञ्जनानां स्वराः न भवन्ति। व्यञ्जनं न उदात्तं न अनुदात्तं न स्वरितम्। उदात्तानुदात्त स्वरितचर्चा केवलं स्वराणाम् एव भवति इति अपि अत्र अवबोद्धव्यं। तर्हि अयं यः अकारः वर्तते, अधः चिह्नम् अस्ति, सः अनुदात्तः। ग्नि इत्यत्र चिह्नरहितः इकारः वर्तते, सः उदात्तः वर्तते। ततः परं मकारात् परं यः ईकारः अस्ति, स ईकारः अत्र उपरि चिह्नम् अस्ति, तर्हि अयं स्वरितः अस्ति। ततः परं किम् आयाति इति चेत् अग्निमीळे ततः परम् एकः पकारः, ततः परम् उकारः, रेफः, ओकारः, अकारः, इकारः, अकारः, अकारः, मकारः इति एवम् एते वर्णाः सन्ति। भवतु, सर्वेषां तत्र आवश्यकता नास्ति। तथापि अत्र वयम् इदं पश्यामः यत् अग्नि इत्यत्र इकारः चिह्नरहितः उदात्तश्च, परन्तु स्वरितात् परम् अत्र एकः चिह्नरहितः, ततः परम् एकः अनुदात्तः, ततः परं चिह्नरहितः इति एवं क्रमः दृश्यते। अनुदात्तात् परं यदि चिह्नरहितः अस्ति, अनुदात्तात् परं चिह्नरहितः उदात्तः इति बोद्धव्यम्। तर्हि अयम् अनुदात्तः, अत्र चिह्नरहितः, तर्हि अयम् ओकारः अस्ति उदात्तः। परन्तु स्वरितात् परं चिह्नरहितः यः भवति, सः प्रचयः इति उच्यते, अथवा एकश्रुतिः इति। तत्र एवं नियमः वर्तते, स्वरितात् परं मध्ये अनुदात्ताः, ततः परम् उदात्तः। यथा अत्र ओकारः उदात्तः वर्तते, अयं यः उदात्तः अस्ति, तस्मात् पूर्वम् एकारः उकारश्च इति एतद्द्वयम् अनुदात्तं वस्तुतः। एकारोऽपि अनुदात्तः वर्तते, एवञ्च उकारः अपि अनुदात्तः आसीत्। परन्तु किं क्रियते, ओका एवं रूपेण स्वरितात् परम् अनुदात्ताः आयान्ति चेत् उदात्तात् अव्यवहितपूर्वं विद्यमानः अनुदात्तः अनुदात्तत्वेन गण्यते। तस्य अधः चिह्नमपि अस्ति, तस्य उच्चारणे अनुदात्तत्वं गण्यते। स्वरितात् परम् अनुदात्तं यावत् मध्ये विद्यमान अन्ये सर्वेपि स्वराः प्रचयाः अथवा एकश्रुतिः इति उच्यते। एकश्रुतिः इत्यस्य अर्थः अत्र वस्तुतः यदुक्तं स्वरितस्य उच्चारणं कथं भवति। स्वरितस्य उच्चारणं स्वरितस्वरे पूर्वार्धभागः उदात्तः, उत्तरार्धभागः अनुदात्तः। परन्तु यः उत्तरार्धभागः अनुदात्तः भवति, तस्य उच्चारणं सदैव अनुदात्तमेव भवेत् इति न। यथा सामान्यतः यदि अ इति वर्णः गृह्यते, तर्हि अ इति प्रथमम् उदात्तः, ततः परम् अनुदात्तः। परन्तु यः अनुदात्तांशः वर्तते, तस्य अनुदात्तमेव उच्चारणं कदा भवति तद्विषये उक्तं। यदि स्वरितात् परम् उदात्तः अस्ति अथवा स्वरितः अस्ति, अन्यथा तु तस्य उच्चारणम् उदात्ततरं भवति, उदात्तात् अपि ऊर्ध्वं भवति। यथा अग्नि, अग्नि, नी। यतोहि किमस्ति, अनुदात्तस्य अधोभागे अनुदात्तः अधोभागे निष्पन्नः भवति, उदात्तः ऊर्ध्वभागे निष्पन्नः भवति। स्वरितस्य पूर्वार्धभागः उदात्तः, तर्हि उदात्तस्य स्वरितस्य पूर्वार्धभागस्य उच्चारणं समकक्षम्। अग्निमी एवम् अग्निमी। अधुना अयं यः ईकारः वर्तते, स तु स्वरितः वर्तते, तर्हि तस्य उत्तरार्धभागः अनुदात्तः भवतु, परन्तु तस्मात् परम् एकारः वर्तते, स च प्रचयः अस्ति, सः अनुदात्तः, सः उदात्तः नास्ति, स्वरितोऽपि नास्ति। तर्हि
अस्य स्वरितस्य उत्तरार्धभागस्य उच्चारणम् उदात्ततरं कर्तव्यम्। उदात्तात् अपि उपरितनभागात् निष्पादनं कर्तव्यम्। तत् कथं स्यात्? अग्निमी एवं रूपेण उपरितनभागात् निष्पत्तिः तस्य। तर्हि ईकारस्य उच्चारणं वस्तुतः मूलतः शुद्धस्य अ, स्वरितस्य ईकारस्य उच्चारणम् ई ई इति आवश्यकं, परन्तु तद् अधुना किमस्ति? ई ई उपरि गतम्। तर्हि एवं रूपेण तस्य उदात्ततरं श्रवणं भवति। एवञ्च ये प्रत्ययाः भवन्ति तेषाम् उच्चारणं तत् उदात्ततरसमकक्षं भवति। अग्निमीडे पुरोहि एवं रूपेण तत् कर्तव्यं भवति। अग्निमीडे। तर्हि प्रत्ययानाम् उच्चारणं स्वरितस्य यः उदात्ततरः भागः वर्तते, उदात्ततरं श्रवणम् अस्ति, तत्समकक्षं कर्तव्यं। तस्मात् एतेषां न अनुदात्तम् उच्चारणं न उदात्तम् उच्चारणं, किं तर्हि उदात्ततरम् उच्चारणं ते भवन्ति। एकश्रुति इत्यस्य अर्थः स्वरितस्य उत्तरार्धभागेन समकक्षाः समानं तेषाम् उच्चारणं भवति एकश्रुतिः इति। एवं रूपेण अत्र अपरम् उदाहरणं वयं स्वीकुर्मः। इदमेकम् उदाहरणम् अस्ति। अत्र अ, इदं चिह्नरहितं, तर्हि अयम् उदात्तः वर्तते, अयं स्वरितः वर्तते। अत्र एकः अनुदात्तः दृश्यते। ततः परं चिह्नरहितः, अनुदात्तात् परं चिह्नरहितः उदात्तः, तर्हि अयम् एकारः उदात्तः, अयम् अनुदात्तः। स्वरितात् परं मध्ये एतौ द्वौ आकारः एकारश्च। तर्हि स्वरितात् परं यः आकारः एकारश्च सः यद्यपि चिह्नरहितः तथापि न उदात्तः। तर्हि किमस्ति? वस्तुतः स्वरितात् परम् एते सर्वे अनुदात्ताः आसन्, परन्तु कः नियमः कृतः? स्वरितात् परम् केचित् अनुदात्ताः, ततः परम् एकः उदात्तः, तर्हि एकारः उदात्तः। तर्हि उदात्तात् पूर्वं विद्यमानः अनुदात्तः अनुदात्तत्वेन गण्यते, तर्हि अयम् एकारः अनुदात्तः इति स्थितिः। एते वस्तुतः अनुदात्ताः आसन्, एतौ अनुदात्तौ स्तः, तथापि तेषाम् अधुना एकश्रुतिः इति गणना एकश्रुतित्वेन गणना कर्तव्या। तर्हि तेषाम् उच्चारणम् अत्र यः अकारः वर्तते तस्य उदात्ततरं श्रवणं भवेत्, तत्समकक्षं स्यात्। त्वाग्ने दीवे दी एवं रूपेण तत् कर्तव्यं भवति। तर्हि प्रचयौ अनुदात्तः उदात्तः, अयम् उदात्तः अयं स्वरितः इति। एवम् इतोपि किमपि उदाहरणम् अस्ति वा? इदमेकम् अस्ति। अत्र वयम् इदम् अत्र द्रष्टुं शक्नुमः। अ, अयम् उदात्तः स्वरितः, अ, अत्र अनुदात्तः, अत्र चिह्नरहितः अयम् उदात्तः। तर्हि उदात्तात् पूर्वम् एकः अनुदात्तः इति गणनीयः। अत्र स्वरितात् परं मध्ये एतावन्तः स्वराः सन्ति: यु, आ, ए, अ, या, ओ इति एते स्वराः सन्ति। एते सर्वेपि वस्तुतः अनुदात्ताः आसन्, परन्तु कः नियमः? यत् अत्र एतेषां सर्वेषां प्रत्ययः अथवा एकश्रुतिः इति संज्ञा भवति, इति नाम भवति। तर्हि तेषां श्रवणं स्वरितस्य यः उदात्ततरः अंशः वर्तते तत्समकक्षं भवति इति। एवं रूपेण अत्र स्वराणां निवेशः भवति। इतोपि केचित् विशिष्टाः नियमाः सन्ति, तथापि अत्र अस्माकं स्वरनिर्णयः इति मुख्यं कार्यं नास्ति।
अस्माकं मुख्यं कार्यं तु कथं स्वरपरिचयः किञ्चित् भवति यथा प्रकरणं तावत् अस्माभिः द्रष्टव्यं। तस्मात् एतानि अत्र स्वरितस्य उदाहरणानि। तर्हि एतावता किम् आयातमिति चेत् स्वराणां ह्रस्वदीर्घप्लुताः उदात्तानुदात्तस्वरिताः अनुनासिक अननुनासिका अनुनासिक अनुनासिका अननुनासिकाः अथवा निरनुनासिकाः इति एवं रूपेण अस्माभिः विषयाः आलोचिताः। संक्षेपेण यदि सङ्गृह्णीमः तर्हि ह्रस्वः दीर्घः प्लुतः उदात्तः अनुदात्तः स्वरितः अनुनासिकः अननुनासिकः च इति वस्तुतः अस्माभिः इदं प्रामुख्येन आलोचितम्। तत्र ह्रस्वदीर्घप्लुत संज्ञा विधायकम् एकं सूत्रमस्ति। तत् सूत्रं किमिति चेत् इदं सूत्रं ऊकालो ह्रस्वदीर्घप्लुतः। ऊकालो ह्रस्वदीर्घप्लुतः। तत्र सूत्रस्य किञ्चित् अर्थः आलोचनीयः। ऊकालः अच् ह्रस्व सन्धिविच्छेदः आदौ क्रियते पदच्छेदः। अच् ह्रस्व दीर्घ प्लुतः इति अत्र सन्धिविच्छेदः वर्तते। ऊकालः अच् ह्रस्व दीर्घ प्लुतः। अत्र सूत्रार्थकाले सूत्रार्थः कः उक्तः इति चेत् एवं रूपेण वर्तते। वाम उच्चारणस्य कालः इव उच्चारणस्य कालः यस्य अचः सः अच् क्रमात् ह्रस्वसंज्ञः दीर्घसंज्ञः प्लुतसंज्ञः। लघुसिद्धान्तकौमुद्यां वाम काल इव काल यस्य इति लिखितमस्ति। वाम काल इव कालो यस्य सोच क्रमात् ह्रस्व दीर्घ प्लुतसंज्ञः इति लिखितमस्ति। अत्र वाम काल इव कालो यस्य सोच इत्यादिकं यदस्ति किमिदम् इति प्रश्नः उदेति। तत्र किं कर्तव्यमिति चेत् एवं खलु किमिदं वाम इति। तर्हि तत्र वाम इति वस्तुतः कुक्कुटः मुर्गा इति उच्यते। कुक्कुटः कुक्कुटः रौति प्रातः प्रत्यूषे सूर्योदयात् पूर्वं सः ध्वनिं करोति रवं करोति रौति। तस्य ध्वनिः कु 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 इति सामान्यतः भवति। तर्हि तस्य पूर्व प्रथमध्वनिः ह्रस्व ह्रस्वः द्वितीयध्वनिः दीर्घः तृतीयध्वनिः प्लुतः इति सामान्यतः श्रूयते। तत्र कुक्कुटस्य ध्वनौ कु इति श्रवणं भवति। तस्मात् तत्र ततः ऊकारः गृहीतः। एवञ्च अस्मादेव कारणात् पाणिनिमुनिना ऊकालः इति उक्तम्। ऊकालः इत्यस्य अर्थः ऊकारस्य कालः इति। ऊकारस्य परन्तु ऊकारस्य इति अत्र अपेक्षितं नास्ति। एकः एव ऊकारः नास्ति। सवर्णदीर्घः भवति किल सवर्णदीर्घः। तर्हि अत्र वस्तुतः एकः उकारः ततः परम् एकः ऊकारः ततः परं पुनः प्लुतः इति त्रयः सन्ति। यदि मेलनं क्रियते चेत् सवर्णदीर्घः भवति। तस्मात् त्रयः उकाराः इति अत्र वस्तुतः वक्तुमिष्टं। त्रयः उकाराः परन्तु सन्धिः क्रियते चेत् ऊ इति दीर्घः एव लभ्यते सन्धिनियमेन। तस्मात् अत्र यः ऊ वर्तते तस्य बहुवचनं कर्तव्यं। यथा यदि वयं क ततः परं ख कः च खः च
गः च इति एवं संधिं कुर्मः समाह इतरेतर योग द्वन्द्वं कुर्मः चेत् क ख गाः इति बहुवचनं कर्तव्यं भवति, त्रयः सन्ति। तद्वदत्र उः ऊः ऊश्च इति एतेषां बहुवचनं कर्तव्यं। किं तत् स्यात् इति प्रश्नः भवति। कखगाः इति सरलमस्ति, यतोहि अत्र अकारान्तं वर्तते। अत्र किं कर्तव्यम्? एते पुल्लिङ्गाः ग्राह्याः। एते यदि पुल्लिङ्गाः तर्हि ऊकारस्य पुल्लिङ्गी बहुवचनम् आनेतव्यम्। तत्र एकः शब्दः वर्तते सुलु इति। अयं पुल्लिङ्गी ऊकारान्तः, तस्य बहुवचनं सुल्वः इति भवति। तर्हि कि यदि सुलु इत्यत्र सु नास्ति, लकारः नास्ति, केवलम् उकारः गृह्यते, उकारः एव गृहीतः, तर्हि बहुवचनं किं स्यात्? वः इति। तर्हि उः उः च उः ऊ उः च ऊश्च तर्हि वः इति स्यात्, वः। इदमवगम्यते। ऊकारस्य प्रथमा बहुवचनं वः। अधुना तेषाम् इति वक्तव्यमस्ति, तेषां। तर्हि ऊ इति एतेषाम् उकारत्रयस्य, ऊकाराणाम् उकारत्रयस्य बहुवचनं कर्तव्यमस्ति। तर्हि केवलम् ऊ वर्णस्य यदि बहुवचनं क्रियते, केवलम् ऊ वर्णस्य बहुवचनं, तद्भवति वाम्, तेषां वाम्। तर्हि इदं वाम् किमस्ति? ऊ वर्णस्य बहुवचनं षष्ठ्याम्। तर्हि ऊकाराणाम् इति वक्तुम् इष्टम्। तर्हि ऊकाराणां कालः इव कालः इति, ऊकाराणां कालः। तर्हि उकारस्य उकारस्य उच्चारणस्य कृते अपेक्षितः कालः यावान् अस्ति, तावान् कालः यस्य कस्यापि अचः अस्ति चेत्, यथा एकः कुक्कुटस्य यत् कुक्कुटः रौति, तत्र तस्य यः ध्वनिः रवः, तस्य प्रथमः भवति उ, कु इति भवति, ततः उ इति गृहीतः। तदर्थं यावान् कालः अपेक्षितः, तावान् कालः यस्य कस्यापि स्वरस्य उच्चारणार्थम् अपेक्षितः अस्ति चेत् स स्वरः ह्रस्वः इति वक्तव्यम्। तथैव उ इति कुक्कुटस्य ध्वनौ द्वितीयः ध्वनिः भवति, सः उ इति भवति, दीर्घः सः उच्यते। तर्हि ऊकारस्य उच्चारणार्थं यावान् कालः अपेक्षितः, तावान् कालः यस्य कस्यापि अचः उच्चारणार्थम् अपेक्षितः भवति चेत् सः अच् दीर्घः इति वक्तव्यम्। एवञ्च ऊ इति तृतीयः ध्वनिः वर्तते, सः प्लुतः इति वक्तव्यम्। अस्य प्लुतस्य उच्चारणार्थं यावान् कालः अपेक्षितः भवति, तावान् कालः यस्य अन्यस्य कस्यापि अचः उच्चारणार्थम् अपेक्षितः अस्ति, तदा सः प्लुतसंज्ञः भवति। तदेव अत्र वृत्तौ लिखितमस्ति, वाम कालः इव कालः यस्य, यस्य। तर्हि यदि अत्र वयं यस्य अचः इति कुर्मः, वाम कालः, वाम इति उकाराणां कालः, उकाराणाम् उच्चारणस्य कृते अपेक्षितः कालः, इव अर्थात् तावान् अथवा तादृशः कालः, उच्चारणार्थम् अपेक्षितः कालः यस्य अचः, यस्य स्वरस्य भवति, सः अच् क्रमात्, यदि यदि ह्रस्वः प्रथमः उकारः तस्य कृते ह्रस्वः, द्वितीयः उकारः तस्य कृते प्लुतः, तृतीयस्य कृते द्वितीयस्य कृते दीर्घः, तृतीयस्य कृते प्लुतः इति एवं संज्ञाक्रमेण भवति। तदेव अत्र वाम काल इव काल कालो यस्य सोच क्रमात् ह्रस्व दीर्घ प्लुत संज्ञा स्यात्। अथवा अत्र विस्तरेण अर्थः किञ्चित् लिखितः वर्तते, वाम उच्चारणस्य कालः इव उच्चारणस्य कालः यस्य अचः अथवा स्वरस्य सः अच् क्रमात् ह्रस्वसंज्ञः दीर्घसंज्ञः प्लुतसंज्ञः स्यात् इति सूत्रार्थः अत्र आयाति। तर्हि एवं रूपेण
ऊकालो ह्रस्व दीर्घ प्लुतः इति सूत्रस्य अत्र व्याख्या वर्तते। एवं रूपेण सूत्रार्थः कृतः, परन्तु अस्य आलोचना अस्माभिः इतः पूर्वं कृता वर्तते। ह्रस्वस्य उच्चारणार्थं कियान् कालः अपेक्षितः, के ह्रस्वाः के न ह्रस्वाः इति एवं रूपेण विस्तरशः आलोचना जाता। अधुना सूत्रशः आलोचना कृता। एवञ्च उच्चैरुदात्तः नीचैरुदात्तः समाहारः स्वरितः इति विषयेपि अस्माभिः आलोचना कृता। इतोपि एकस्य आलोचना किञ्चित् कर्तव्या वर्तते। मुखनासिकावचनोऽनुनासिका नासिकः इति एवम् एकं सूत्रं वर्तते। मुखनासिकावचनोऽनुनासिकः इति। तत्र कानिचन चिह्नानि यदि स्युः उत्तमं भवति। तत् किं चिह्नं? हा, तत् टङ्कनं न भवति इति समस्या जाता। मुखनासिकावचनोऽनुनासिकः इति अस्ति। इदं सूत्रमस्ति। अस्य किञ्चित् पदच्छेदः सर्वादौ क्रियते। मुख नासिका वचनः अनुनासिकः। अनेन अनुनासिकसंज्ञा विधि। मुखनासिका वचनः, वचन किमिदं वचनः इति? उच्यते अथवा उच्चार्यते इति वचनः। अर्थात यस्य उच्चारणं भवति सः वचनः इति उच्यते। यदि अ इति वदामि तर्हि अ इति वचनः, तस्य अ इति वचनः अस्ति, उच्चारितः अस्ति। तर्हि मुखनासिका इति द्वितीयः शब्दः अत्र। मुखनासिका इत्यस्य समासः कथं चेत् मुखसहिता नासिका, मुखनासिका। अत्र सहित शब्दस्य सहितांशस्य लोपः मध्यमपदलोपी समासः भवति। मुखसहिता नासिका, मुखनासिका। मुखनासिका वचनः मुखनासिकया उच्चार्यते, सः मुखनासिकया वचनः, मुखनासिका वचनः। मुखनासिकया वचनः, मुखनासिकया यस्य उच्चारणं भवति सः मुखनासिका वचनः। अर्थात मुखेन नासिकया च यस्य उच्चारणं भवति सः मुखनासिकः, मुखनासिका वचनः। यदि कश्चित् एवं मुखनासिका वचनः वर्तते सः अनुनासिकः इति तस्य संज्ञा भवति। तत्र तर्हि किमिदं मुखनासिका वचनः इति? तर्हि समकालं मुखं नासिका च उच्चारणार्थं यो योजनी योजनीये। तर्हि कथम् इति चेत् यथा पूर्वमुक्तम् आ इति शुद्धः आ इति वर्तते, परन्तु तत्र यदि आ एवं चिन्तयामः, एतावान् कालः एवं अङ्गुल्याः एतावान् कालः इत्थम् आ इति उच्चारणार्थं तस्मिन्नेव कालांशे आ इति नासिका अपि अन्तर्भाविता। आ इति यदुक्तं तदानीम् अनुस्वारस्य उच्चारणं स्वरोच्चारणात् परं भवति। आ इति अनन्तरं कर्तव्यम्। अनुनासिकस्य तथा अनन्तरं न भवति, समकालं भवति। तर्हि आ इति इदं भवति मुखसहित मुखनासिका वचनः। मुखेन नासिकया च समकालम् उच्चारणं क्रियते, तर्हि अयं भवति मुखनासिका वचनः। अयम् अनुनासिकः इति उच्यते। एवञ्च अनुनासिकस्य प्रकटनार्थं सामान्यतः एवं रूपेण चन्द्रः बिन्दुः इति चिह्नं व्यवह्रियते। अनेन अनुनासिकः प्रकट्यते चिह्नेन। तर्हि एवं रूपेण मुखनासिका वचनोऽनुनासिकः। तर्हि के अनुनासिकाः भवन्ति इति चेत् सर्वे स्वराः अनुनासिकाः भवन्ति, अननुनासिकाश्च भवन्ति। एवञ्च य व ल, य व ल
एवञ्च य म येषां यवला यवला यव यवल यवल इति एतेपि अनुनासिकाः सन्ति अन्यत्र अनुनासिकत्वं न भवति तस्मात् सर्वे स्वराः यवलाश्च यवलाश्च अनुनासिकाः भवन्ति इत्यत्र बोद्धव्यं तर्हि एतावता इदमायातं यत् अ, ऊकालो झ्रस्व दीर्घ प्लुतः उच्चैरुदात्तः नीचैरुदात्तः समाहारः स्वरितः मुखनासिका वचनोनुनासिकः इति एतेषां सूत्राणाम् आलोचना एतावता समाप्ता एवञ्च तद्विषये स्वराः कानि व्यञ्जनानि कथं तेषां निष्पत्तिः भवति इति विषये अत्र आलोचना अस्माभिः कृता किमपि अवशिष्टं चेत् किञ्चित् द्रष्टव्यं भवति कोऽपि विषयः यदि अवशिष्टः स्यात् किञ्चित् द्रष्टव्यम् नैव सम्प्रति तथा तथा चिन्ता नास्ति अग्रिमसूत्रे तत्र किञ्चित् द्रष्टव्यं स्यात् तावता तथा चिन्ता कर्तव्या नास्ति कश्चित् प्रश्नोऽस्ति चेत् ग्रहीतुं शक्यः अन्यथा अस्य अत्र विरामः कर्तुं शक्यते यतोहि अग्रिमं सूत्रं तस्य चर्चायाः कृते अ, कालः अपेक्षितः भवति तत् पृथगेव भवतु अलं किल नास्ति प्रश्नः नास्ति। एवं भवतु सम्यक् तर्हि अत्र विरम्यते हरि ओम्